मुररीकृत्य तं मुररीकृत्य यथामति अत्र प्रस्तोष्यामि। अद्वैतरीत्या प्रस्तोष्यामि अहम्। प्रकृतं सरामः इदानीं सर्वशास्त्र आधाररूपा प्रदीपवत् सर्वार्थवद्योतिनी कर्तव्य बोधिका मनुष्याणां सुखशान्ति साधिका धर्मार्थ काम मोक्षाख्याः चतुर्वर्ग अवाप्ति रूपा सकल पाप ताप कल्मषहारिणी अमृत अद्वैतामृतवर्षिणी यं श्रीमद्भगवद्गीता वर्तते। यं भगवद्गीता विभिन्नेषु दार्शनिकेषु निर्लिप्ता आध्यात्मिक तत्व निरूपणपरा वैदिक धर्म मात्र अनुसारिणी निःश्रेयस साधिनी तापत्रय नाशिनी राजते। अस्यां गीतायां प्रायः सर्वेषां दर्शनानां नाम सांख्य योग मीमांसा अद्वैतादीनां सिद्धान्तानां तत्र तत्र प्रतिपादनं वर्तते। तत्तदाचार्याः तत्तद्दर्शनं सबलीकर्तुं इमां गीतां च प्रमाणीकुर्वन्ति। किञ्च श्रीमत्शङ्कराचार्यैः अपि प्रस्थानत्रयेषु इमां स्मृतिप्रस्थानत्वेन स्वीकृत्य अस्याः उपरि भाष्यम् अकारि। शाङ्कर भाष्यानुसारेण किञ्च उपक्रम उपसंहार न्यायानुसार लिंगेन अस्याः ज्ञानयोगे एव तात्पर्यम् इति अद्वैतराद्धान्तः। यस्मात् इयं गीता सर्वेषां दर्शनानां मतपोषिका वर्तते। तस्मात् अस्याः तात्पर्यं कुत्र इति निर्णेतुं न शक्यते इति केषाञ्चन मतिः। परं श्रीमत् शंकर भगवत्पादाः उपक्रम उपसंहारादि लिंगैः अस्य ज्ञानयोगे तात्पर्यम् इति राद्धान्तयन्ति। किञ्च सर्वोपनिषदो गावः दुग्धा गोपालनन्दनः इति श्लोकेनापि उपनिषत् प्रतिपाद्यम् अद्वैततत्त्वमेव अत्र अष्टादशभिः अध्यायैः सप्तशतश्लोकैश्च गीतायं पूर्णा निःश्रेयस प्राप्ति उपायं स्वभाव मधुरैः पदविन्यासैः प्रतिपादयति इति निश्चितम्। श्रीकृष्णस्य वचनानि अमृतप्रायाणि दृश्यन्ते महाभारते सर्वत्र। अर्जुनाय उपदेशस्तु बन्धं बन्धकारणं मोक्षं मोक्षसाधनानि च उपनिषद्वाक्यानुसारेणैव प्रदर्शयन् ब्रह्मसूत्रवत् पृथक् शास्त्रत्वेन इमां प्रथां लभते इयं भगवद्गीता। वस्तुतः अत्र आत्मदर्शने नैके उपायाः वर्तन्ते इति प्रतिपादितम् अस्ति। कर्म आत्मदर्शन आत्मलाभाय अथवा मोक्षाय आत्मदर्शनाय वा कर्मसाधनम् इति प्रतिपादितं। भक्तिरपि साधनं वर्तते इत्यपि प्रतिपादितं भागवताः वदन्ति। किञ्च ज्ञानमेव अत्र प्रतिपादितं मोक्षसाधने इत्यपि गीतायां प्रतिपादितम् अस्ति। इमं त्रयं प्रतिपाद्य अहं तत् श्लोकं प्रति आगच्छामि क्रमशः। तत्र भगवान् तत्र गीतायां कुरु कर्मैव तस्मात् त्वं कर्मण्येवाधिकारस्ते मा फलेषु कदाचन कर्मण्येव हि संसिद्धिम् आस्थिता जनकादयः इत्यादि वचनैः। मम वचनं श्रूयते किल? एवं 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 वर्णाश्रम कर्माणि अवश्य कर्तव्यत्वेन विदधाति विविधैः श्लोकैः श्लोकभागैश्च। कर्मशब्दस्य चलनात्मकेषु लौकिकेषु किञ्च वैदिकेषु सर्वत्र प्रसिद्धावपि भगवतः यत् वचनं स्वे स्वे कर्मण्यभिरतः सिद्धिं प्राप्नोति इति। किञ्च स्वकर्मणा तम् अभ्यर्च्यं सिद्धिं विन्दति मानवः इति प्रतिपाद्य कर्मण्यावधिकारस्ते मा फलेषु कदाचन इति फलत्यागवचनाच्च कर्मशब्दः अत्र वैदिककर्मपरः इति निश्चीयते, लौकिककर्मपरः न। यतः लौकिककर्म यदि लौकिककर्मपरः इति स्वीक्रियते तर्हि लौकिककर्म कुर्वतः फलत्यागे जीवनलोपप्रसङ्गः संसारलोपप्रसङ्गः प्रसज्येत। तस्मात् वैदिककर्मपरः इति अत्र अयम् अर्थः स्वीक्रियते।
किंच विभिन्नैः श्लोकैः कुरु कर्मैव मया इदानीं प्रतिपाद्यते भगवद्गीतायाः तात्पर्यं कर्मणि एव वर्तते इति। अनन्तरं भक्त्यां भक्तियोगे वर्तते इति प्रतिपाद्यते। अनन्तरं ज्ञानयोगे यत् अस्माकं सिद्धान्तः तत्र प्रतिपाद्यते। अनन्तरम् अधिकारिभेदेन यत् पूर्वं यत् मह्यं प्रदत्तः आसीत् विषयः ध्यानेन आत्मनि इति श्लोकं स्पृष्ट्वा अग्रे सरामि पुनः अनन्तरम् उपसंहारं करोमि मद्वचनस्य। कुरु कर्मेव तस्मात् त्वम् इत्यादि विभिन्नैः वचनैः कर्मण्येव भगवद्गीतायाः नियोजना वर्तते इति स्पष्टम् अस्ति। किंच भगवान् तत्र तत्रैव युद्धस्व भारत इति अर्जुनाय उपदिदेश। अर्थात् युद्धात् उपरमणं मा कार्षि इति अर्थः। नाम युद्धात् उपरमणाय ये ये हेतवः अर्जुनेन दत्ताः ते वस्तुतः न सदहेतवः अपि तु हेत्वाभाषाः इति इदं संबोध्य अर्जुनाय अर्थात् एतत् सर्वं बुबोध्य युद्धं कुरु इति भगवान् अर्जुनाय उपदिदेश भगवता उपदेशः दत्तः। इदानीं तर्हि काचन शंका वर्तते, युद्धं तु पापाय भवति, तस्मात् कथं भगवान् उपदेशं यच्छति, अर्जुनं प्रेरयति इति चेत् तत् धर्मयुद्धं वर्तते। तस्मात् किंच क्षत्रियस्य स्वधर्मो वर्तते युद्धं, तस्मात् स्वधर्मात् क्षत्रियस्य तत्र पापं न भवति इति कृत्वा भगवान् प्रचोदयति अर्जुनम्। इदानीं पुनः प्रथमे अध्याये वर्णितमस्ति, जायते व्रणः युद्धस्य फलस्वरूपम् अर्जुनः श्रीकृष्णाय वदति, जायते वर्णशङ्करः इति वदति। तत्कारणादपि युद्धं न करोमि इति अर्जुनः वदति। तदा तस्य समाधानार्थं एवम् उच्यते, वर्णसाङ्कर्यं तु न भवेत्, यतः सर्वेषां योद्धॄणां पत्न्यः स्वधर्मपराः भवन्ति, तस्मात् न स्वधर्मात् व्यभिचरेयुः इति कारणात् तस्याः शङ्कायाः परिहारः कृतः। तस्मात् एवं रूपेण ये कर्मिणः वर्तन्ते भगवद्गीतायाः तात्पर्यं कर्मणि वर्तते इति स्वमतं दृढीकुर्वन्ति, प्रतिपादयन्ति। ततः परं ये भागवताः वर्तन्ते ते भगवद्गीतायाः तावत् किम् ईश्वरभक्तिविधाने महान् तात्पर्यम् अस्ति, महत् तात्पर्यम् अस्ति इति भागवताः वदन्ति। तथा हि गीतायाम् उक्तम् अस्ति, चतुर्विधा भजन्ते मां जनाः सुकृतिनो अर्जुनः, आर्तो जिज्ञासु अर्थात् ज्ञानी च भरतर्षभः इति। भगवद्भक्तः सुकृतीनाम् एव लाभम् उक्त्वा आर्तादीनां चतुर्णां भक्तत्वेऽपि ज्ञानी निष्कामभक्तः मद् अभिन्नः इति अवोचत्। किंच नवमे अध्याये अपि अनन्याश्चिन्तयन्तो मां नित्य उक्ता उपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम् इति भगवान् स्वयं वदति। अर्थात् पद्येन अहमेव भगवान् वासुदेवः भक्तिरभेद भावना रूपा कर्तव्या इति व्याख्याय तेषाम् अनन्य भावेन भजतां योगक्षेमं वहाम्यहम् इति। तैः कुटुम्बरक्षणाय अपि चिन्ता प्रयासः न कर्तव्यः, चिन्ता न कार्या, तत्सर्वम् अहं पश्यामि। अत्र पत्रं पुष्पं फलं तोयम् इत्यादिभिः तैः भक्ति कर्तव्या, तस्यापि यत् करोषि यदस्नासि इत्यादिना स्वीय कुटुम्बरक्षायै भजनस्य सुकरत्वं प्रशंसंस भगवान् तत्र। किंच दशमे मच्चित्ता मद्गणप्राया बोधयन्तः परस्परं कथयन्तश्च मां नित्यं नित्य उक्ता उपासते इति। तेषां सार्वाधिकं भजनं किंच भगवत्प्राप्तिम् अवोचत्। एवं बहुत्र नाम किं भक्तेः भक्तानां
विषये उक्तं, किन्तु भक्तेः महात्म्यम् उक्तम्। अहम् अज्ञानजं तमः नाशयामि आत्मभावस्तो ज्ञानदीपेन भास्वता इति भक्तानां भगवत् अनुग्रहादेव भगवत् अनुग्रहात् विना एव श्रवण मनन निध्यासनानि तत्त्वसाक्षात्कारं स्पष्टम् आह। एवं तथा एकादशेऽपि मत्कर्म कृत् मत्परमो मद्भक्तः मद्भूतः संगवर्जितः निवरः सर्वभूतेषु यश मामेति पाण्डवः इत्यनेन भक्तिमेव भगवत्प्राप्ति उपायं वदति भगवान् श्रीकृष्णः। किञ्च द्वादशे अपि मया वेश्य मनो ये मां नित्य उक्ता उपासते श्रद्धया परयोपेता ते मे युक्ततमा मताः इति। अनेन निर्गुण ब्रह्म उपासना अपेक्षया सगुण ब्रह्म उपासनस्य सौलभ्यं भगवत्प्राप्ति साधनत्वं च वदति भगवान् श्रीकृष्णः इति भागवताः वदन्ति। अष्टादशे अपि तमेव शरणं गच्छ सर्वभावेन भारतः इति अनेन ईश्वर शरणागति विधाय मन्मना भव मद्भक्तः मद्याजी मां नमस्कुरु इति भक्तिमेव दृढीचकार। सर्वमेतत् गीतायाः भक्तिशास्त्रत्वे स्पष्टं लिङ्गम् इति मे अभिप्रायः। परन्तु भगवत्पादास्तु पादकं शास्त्रम् इति उक्तम्। इदानीं तावत् भागवतमतानुसारम् इदं भक्तिशास्त्रम् इदं गीताशास्त्रम् इति उक्तम्। इदानीं तावत् भगवत्पादाभिमतं यद् ज्ञानशास्त्रं तद् उच्यते। ज्ञानं च अद्वैतज्ञानं जीवब्रह्म अभेदपरकम् इति अस्मत् तत्र जीवब्रह्म ऐक्यबोधकानि वाक्यानि नैकानि सन्ति। उपनिषत्सु असकृत् श्रूयन्ते, किञ्च गीतायाम् अस्यामपि बहुत्र श्रूयते। तत्र एकं वाक्यम् अस्ति, क्षेत्रज्ञं चापि मां विद्धि इति श्लोकांशमेव स्वीकृत्य किञ्चित् यदि विचार्यते, क्षेत्रज्ञं जीवं मां च विद्धि इति वचनेन एव जीवब्रह्मणोः अभेदं ज्ञायते स्पष्टम्। अत्र क्षेत्रज्ञपदं न च सर्वज्ञपरम्, अपि तु पैङ्गिरहस्य ब्राह्मणे एतदुच्यते, तदेतत् सत्त्वं येन स्वप्नं पश्यति अथो योऽयं शारीरः उपदृष्टा सः क्षेत्रज्ञः इति पैङ्गिरहस्य रहस्य ब्राह्मणे उक्तम् अस्ति। अर्थात् अंतःकरण व्यतिरिक्तस्य जीवस्य क्षेत्रज्ञपदवाच्यत्वम् अत्र आह इति एकं मतमिदं। पुनः तत्रैव आह महाभूतानि अहङ्कारः बुद्धिम् अव्यक्तमेव च इन्द्रियाणि दशैकं च पञ्चचेन्द्रियगोचराः इच्छा द्वेषः सुखं दुःखं संघातश्चेतनाधृतिः। अर्थात् क्षेत्रज्ञस्वरूपम् अत्र विवृत्य तत्र अभिमानवान्, अर्थात् तत् एतेषां संघातः शरीर इंद्रिय प्राण समूह भूतः यदस्ति तत्र यः अभिमानवान् वर्तते सः क्षेत्रज्ञः इति अभिप्रायः। अत्र चेतना तत्र आत्मचैतन्य तादात्म्येन अहं चेतनः इति बुद्धि विषयता वर्तते। किंच तत्र जीवस्य विशेषणांश परित्यागेन ईश्वर अभेद ज्ञानं ज्ञानपदस्य मुख्यार्थः इति सिद्धान्तः। इतरत्तु सर्वम् अज्ञानम् इति उच्यते। किमर्थं सा विद्याया विमुक्तये इति श्रवणात्। अपि च तत्रैव गीतायां ज्ञानी तु आत्मैव मे मतम् इति भगवद्वचनं जीवब्रह्मैक्यं स्पष्टमाह। तेषां ज्ञानी नित्ययुक्तः एकभक्ति विशिष्यते इत्यपि अस्ति। एकभक्तिः अर्थात् एकस्मिन् स्व अभिन्ने ब्रह्मणि ज्ञानरूप भक्तिमान् इति अर्थः। न सर्वभूतेषु येनैकं भावम् अव्ययम् ईक्षते इति वदन् भगवान् सर्वशरीरेषु जीवरूपेण
यो वर्तते अविभक्तं विभक्तेषु उपाधि भेद भिन्नेषु देहेषु तम अविभक्तं जीवं पश्यति इति जीव ब्रह्मणोः अभेदमेव प्रतिपादयति तदेव ज्ञानम् इति शाङ्करराद्धान्तः। अत्र कश्चन विचारणीयः अंशः वर्तते। कदाचित् केचन भाष्यकाराः एवं भाष्यकर्तारः एवं आक्षिपन्ति जीवब्रह्मणोः अभेदप्रतिपादकम् इदं गीताशास्त्रम् इति उच्यते भवद्भिः। तर्हि तत्रैव गीतायां नत्वेवाहं जातुनासं नत्वं नेमे जनाधिपाः इति पारमार्थिकनित्यत्व उपदेशसमये अहं त्वम् इमे सर्वे वयम् इति व्यपदेशात् औपाधिक भेदवादः निरस्तः। यदस्माकं सिद्धान्ते वर्तते अयं यः भेदः अहं त्वम् इमे इति सर्वे ये भेदाः वर्तन्ते ते भेदास्तु औपाधिकाः उपाधिगताः न तु पारमार्थिक सत्तायां तद् अङ्गीक्रियते। परन्तु भगवान् स्वयमेव वदति न त्वेवाहं जातुनासं न त्वं नेमे जनाधिपाः इति भगवद्वचनादेव औपाधिकभेदवादः यदस्माकं वादः सः वादः निरस्तः। आत्मभेदस्य अतात्विकत्वेन तस्य उपदेशसमये भेदोनिर्देशः न संगच्छते। अतो भगवदुक्त रीत्या आत्मभेदः स्वाभाविकः सत्यः इति केचन आक्षिपन्ति। इमं भगवतः इमं वचनं स्वीकृत्य यत् भगवता एव स्वयम् उच्यते अहं त्वम् इमे सर्वे वयम् इति भगवता एव उच्यते। तस्मात् यः औपाधिकः भेदवादः अस्माभिः अङ्गीक्रियते सः औपाधिकभेदवादः भगवान् स्वयं निराकरोति। तस्मात् आत्मभेदस्य भगवदुक्त आत्मभेदस्य किं स्वाभाविकः सत्यः तस्य सत्यत्वम् अस्ति भेदस्य सत्यत्वम् अस्ति इति केचन वदन्ति। परन्तु नैतत् सारम् एतत् नास्ति सत्यम्। तत्र कश्चन न्यायः वर्तते। उद्देश्य विधेय भावेन तत्त्वनिर्णयस्थले उद्देश्य विशेषणम् अविवक्षितम् इति कश्चन न्यायः। अत्र किम् अत्र उद्देश्यं भवति नाम अहं त्वम् इमे सर्वे वयम् इति उद्देश्यपदकम् उद्देश्यं बोधयति। तान् सर्वान् उद्देशीकृत्य तेषां नित्यत्वं विधीयते इत्यत्र न्यायः वर्तते। उद्देश्य विधेय भावेन तत्त्वनिर्णयस्थले उद्देश्य विशेषणम् अविवक्षितम्। उद्देश्यस्य यत् विशेषणं तद् अविवक्षितम्। एतद् अवबोधयितुं दृष्टान्तः दीयते। तत् मीमांसायाम् उच्यते। कश्चन यागसमये गृहं समाष्टि इति उच्यते। गृहस्य सम्मार्जनं कुरु। गृह नाम अत्र पात्रविशेषः। यागसमये कश्चन पात्रविषयः तस्य सम्मार्जनं कर्तव्यम् इति अर्थः। इदानीम् अत्र गृहम् इति द्वितीयान्तं पदं द्वितीया एकवचने वर्तते। तस्मात् इदम् उद्देश्यबोधकं पदं। तर्हि गृहं उद्देश्यबोधकं पदं। तर्हि उद्देश्यं गृहम् उद्दिश्य सम्मार्जनं विधीयते। गृहं नाम अत्र पात्रविशेषः। पात्रविशेषम् उद्दिश्य तस्य सम्मार्जनं विधीयते। परन्तु यज्ञे तावत् किम् एकमेव पात्रं न भवति। तत्र एकवचनेन श्रूयते। अत्र गृहम् इति पदेन या संख्या एकत्वसंख्या स्वीक्रियते तस्य विशेषणम्। अत्र एक ग्रहेकन्यायेन अत्र ग्रहस्य या एकत्वसंख्या वर्तते तत्र वस्तुतः यदि अर्थं कुर्मः ग्रहान् सम्माष्टि इति भवति। अनेके ग्रहाः भवन्ति, अनेकानि पात्राणि भवन्ति, तेषां सम्मार्जनं कर्तव्यम् इति
यथा तत्र ग्रहं तत्र उद्देश्यस्य एकत्वसङ्ख्यायां विवक्षा नास्ति, तथैव अत्र उद्देश्य विधेय किम् अहं त्वम् इमे सर्वे वयम् इत्यत्र भगवतः यद् वचनं तत्रापि उद्देश्य विशेषणम् अस्माकम् अविवक्षितम् नाम पुनः किं च अत्र किं विधीयते नित्यत्वं विधीयते नित्यत्वं तु पूर्वं सिद्धमेव अस्माकं तस्मात् तदेव ग्रहैकत्वन्यायेन अत्र त्वम् अहम् इमे इति बहूनाम् उद्देश्येन नित्यत्वं विधीयते उद्देश्यगतं बहुत्वम् उपमृद्य इति सारं तदेव विवक्षितम् अस्माकं यथा अत्र ग्रहैकत्वन्यायः प्रदर्शितः तेन न्यायेन अस्माभिः यः आक्षेपः कृतः भेदवादस्य सत्यत्वम् आक्षिप्तः तस्य निरासः कृतः किञ्च अन्यः कश्चन पक्षः नित्यो नित्यानाम् इति वर्तते तदपि जीवभेदं प्रतिपादयति इति कश्चन पक्षः नित्यो नित्यानां मध्ये अयम् आत्मा नित्यः इति प्रतिपादयति तर्हि नैके नित्याः पदार्थाः वर्तन्ते इति कृत्वा भेदवादम् अपि प्रतिपादयति चेत् तदपि न यतः अनित्यानां ब्रह्मादि देवानां मध्ये सः नित्यः इति उच्यते मया उच्यते अनित्यानां ब्रह्मादि देवानां मध्ये सः नित्यः आत्मपदार्थः आत्मा इति उच्यते चेतनानां जीवानां चैतन्यप्रदोषः चेतनानां जीवानां सः आत्मा चैतन्यप्रदः यथा अग्निरिवदाहक जलादेः यथा जले दग्धत्वं नास्ति दग्धत्वं तु अग्नौ वर्तते परन्तु उष्णं जलं दहति किल तस्मात् दहनप्रयोजकम् अग्नौ वर्तते प्रयोजकत्वम् अग्नौ वर्तते दहनप्रयोजकः अग्निः इति तस्मात् इयमपि श्रुति भेदवादं न प्रतिपादयति इति कश्चन पक्षः उच्यते पुनः परमार्थदृष्टेः आत्मसाक्षात्कार निवृत्त अज्ञानस्य अज्ञानकृतभेददर्शनं व्यवहारश्च न संगच्छते इति कश्चन पक्षः किञ्चित् प्रविशामि शनैः अन्तः इति न संगच्छते तदपि असारम् एव परमार्थदृष्टेः आत्मसाक्षात्कारः जातः तेन अज्ञानं निवृत्तं पुनः तेन अज्ञानकृत भेददर्शनं पुनः व्यवहारश्च न संभवति इति कश्चन आक्षेपः कृतः इति चेत् तदपि असारं यतः उच्यते यत्र हि द्वैतम् इव पश्यति भवति तत् इतरं पश्यति इति श्रुतैः उपदेशः द्वैतविषये एव न तु आत्मसाक्षात्कारात् पूर्वम् एवं पुनः यत्र तु अस्य सर्वात्मभूत् तत् केन कं पश्येत् इत्यादि श्रुतयः नैकाः श्रुतयः वर्तन्ते याः इमां पक्षम् इमां शङ्कां वारयन्ति पुनः कश्चन इतोपि आक्षेपः वर्तते यदि ब्रह्मज्ञानेन भेदबुद्धेः निवृत्तत्वात् उपदेश अनुपत्ति इत्यादि तदपि न तर्हि यदि ब्रह्मज्ञानेन भेदबुद्धिः निवृत्ता वर्तते तर्हि उपदेशः कथं दीयते चेत् कश्चन न्यायः वर्तते न हि प्रत्यक्षदृष्टेः अनुपत्तिः वक्तुं शक्यते यथा व्यासादयः तत्त्वसाक्षात्कारवन्तः उपदिष्टवन्तः भगवान् अपि प्रपञ्चमिथ्यात्वम् अनुभवन्नपि उपदिशति अन्यथा नासतो विद्यते भावः नाभावो विद्यते सतः इति मात्रास्पर्शादीनाम् असत्वं तस्य सत्वभावं च न उपदिश्येत् भगवान्
तस्मात् गीतायाः तात्पर्यं ज्ञानयोगे इत्येव अद्वैतिनां सिद्धान्तः। इदानीं किम् आरम्भे गीतायाः कर्मयोगे तात्पर्यम् इति प्रतिपादितं, पुनः भागवतमतानुसारं भक्तियोगे तात्पर्यमिति प्रतिपादितं, किञ्च इदानीम् अद्वैतमतरीत्या ज्ञानयोगे एव तात्पर्यम् इति प्रतिपादितम् अस्माभिः। इति प्रतिपादितम्। क्षणमेकम्। तर्हि आत्मदर्शने साधने त्रीणि साधनानि लब्धानि, कर्म भक्ति ज्ञानमिति। तर्हि एतेषु साधनेषु कथं समन्वयः? भगवान् एव स्वयं वदति कुरु कर्मेव तस्मात् त्वं, पुनः स्वे स्वे कर्मणि अभिरतः सिद्धिं प्राप्नोति, कर्मण्येवाधिकारस्ते, किंच कर्मण्येव संसिद्धिम् आस्थिता जनकादयः इत्यादि वचनानां का गतिः यदि ज्ञानयोगे एव तात्पर्यम् इति चेत् कर्म तावत् आत्मदर्शने अथवा मोक्षप्राप्तये सहायकं कारणम् इति भवति इति उच्यते। तद् मोक्षसाधनानि कर्मभक्तिज्ञानभेदेन त्रिविधानि वर्तन्ते इदानीम् उक्तं। तत्तन्मतानुसारं भगवतः करुणा, तर्हि कथं कर्म भगवत्प्राप्तये अथवा मुक्तये सहायकं साधनम् इति जिज्ञासायाम् उच्यते। कर्मणा शुद्धा भक्तिरुदेति, तया शुद्धभक्त्या भगवत् साक्षात्काररूपं ज्ञानं संभवति, तत्र आत्मसाक्षात्कारश्च मोक्षः इति असकृत् वयम् अवोचामः। कर्म भक्त्या ज्ञानमात्रम् उत्पादयति, तेन ज्ञानेन च मोक्षः प्राप्यते। तस्मात् मोक्षसाधने कर्म सहायकम् इति उच्यते। अर्थात् त्रिषु मुक्तिषु क्रममुक्तिप्रदायकम् इदं कर्म इति उच्यते। अत्रयं शङ्का, कर्म पुनः कथं क्रममुक्तिप्रदायकम् इति चेत् भगवत्कर्मणा अन्तःकरणस्य मलं दूरीभूय तत् शुद्धं भवति। शुद्धम् अन्तःकरणं बाह्यविषयं प्रति न गच्छति, सर्वदा अन्तर्विषयं प्रति गच्छति। बाह्यविषयाणाम् अभावे मनसः स्थिरीकरणं भवति। एकाग्रचित्ते च परमात्मनः बिम्बः प्रतिफलति। तस्य फलरूपेण बाह्यविषयेषु वैराग्यम् आगच्छति। ततः सर्वदा अंतर्मुखः सन् परमात्मस्वरूप साक्षात्कारं प्राप्नोति। इयमेव क्रममुक्तिः मन्दमध्यमाधिकारिणां कृते प्रतिपादिता। किंच वार्तिककाराः अपि बृहदारण्यकवार्तिके वदन्ति इति वार्तिककाराणां पङ्क्तिं पठामि इदानीम्। इति एतादृशज्ञाने जननीये परमाधिकारिणां योग्यता आवश्यकी, तदर्थं नित्यकर्मानुष्ठानं, तेन पुण्यसम्पत्तिः, तथा दुरितक्षयः, ततः चित्तशुद्धिः, तथा संसारमण्डले नित्यनित्यविवेकः, तेन वैराग्यं, तथा मोक्षत्वं चेति। एवं क्रमेण साधनचतुष्टय संपत्तिमती योग्यता। किंच कर्म तत्साधनत्यागरूपः संन्यासः, तेन योगः, चित्तस्य बाह्यवैमुख्येन अंतर्मुखता लक्षणः, एवं संपन्न योग्यतावत् एव अधिकारिणः पर्यवसायिना अविद्या तत्कार्यनाशे स्वात्मरूपे ब्रह्मणि अवस्थानम् इति वार्तिककाराणां पङ्क्ति कर्मणः क्रममुक्तिप्रदायकत्व प्रतिपादने सुरेश्वराचार्याणां वार्तिककाराणां पङ्क्ति अस्ति। किंच ब्रह्मात्मैक्य ज्ञाने विचारे असमर्थानां मंद मध्यमाधिकारिणां कृते क्रममुक्ति प्राप्ते कर्म साधनम् इति तत्र वेदान्तेषु प्रतिपादितम् अस्ति। केवलं
वाक्यकाराणां वचनमिति नास्ति, श्रुतौ अपि वर्तते यत् सः उपासकः देवयानं मार्गम् अवलम्ब्य अग्नेः वायुलोकं, वायुलोकात् वरुणलोकं, तस्मात् वरुणलोकात् इन्द्रलोकम्, इन्द्रलोकात् प्रजापतिलोकं गत्वा ब्रह्मलोकम् अवाप्नोति इति कौशितकी उपनिषदि वर्तते। एवं स एतं देवयानं पन्थानम् आसाद्य अग्निलोकम् आगच्छति, स वायुलोकं, स वरुणलोकं, स इन्द्रलोकं, स प्रजापतिलोकं, स ब्रह्मलोकम् इति कौशितकी उपनिषदि एवं वर्णितमस्ति कर्मणः क्रममुक्तिप्रदायकत्वं प्रतिपादने। इत्थम् उपासकः देवयानमार्गेण ब्रह्मलोकं गच्छति, तत्र तत्त्वं साक्षात्कृत्य ब्रह्मणा सह मुच्यते। तत् उक्तं यथा वेदांत विज्ञान सुनिश्चितार्था सन्न्यस्य योगादि यतः शुद्धसत्त्वा ते ब्रह्मलोके तु परांत काले परामृतात् परिमुच्यन्ति सर्वे इति मुण्डके वर्तते। पुनश्च केनोपनिषदि अपि अस्ति तदेव ब्रह्म त्वं विद्धि नेदं यदिदम् उपासते इति तस्य प्रथमखण्डे एव बहुत्र उक्तम् अस्ति। तेन उपासनया साक्षात् मोक्षः न लभ्यते इति तत्र प्रतिपादितम् अस्ति। उपासनया सगुणब्रह्मणः प्राप्ति न तु निर्गुणब्रह्मणः प्राप्ति इति तत्र स्पष्टमस्ति। अनेन कर्म मोक्षप्राप्तये सहायकं कारणम् इति उच्यते। किंच युक्तिप्रस्थाने अपि भगवता तत्र तत्र अर्चिराधिकरणे पुनः कार्यं बादरि अस्य गति उपपत्तेः सामीप्यात्तु तद्व्यपदेशः कार्यात्ते तदध्यक्षेण सह अतः परम अभिधाना इत्यादिभिः सूत्रैः कर्मणः क्रममुक्तिदायकत्वं युक्तिप्रस्थाने अपि प्रतिपादितम् अस्ति। एवं तर्हि कर्मणः क्रममुक्तिप्रदायकत्वम् एतावता सिद्धम्। इदानीं अधिकारभेदेन अधिकारिभेदेन साधनभेदं स्वयं गीता एव वदति। यथा तदेव यः विषयः पूर्वं दत्तः आसीत्, ध्यानेन आत्मनि पश्यन्ति केचित् आत्मानम् आत्मना, अन्ये सांख्येन योगेन कर्मयोगेन चापरे इति साक्षात् भगवान् एव श्रीमद्भगवद्गीतायाम् अधिकारिभेदं निर्दिश्य तत्तदधिकारिणां कृते तत्तन्मार्गाः तत्तत्साधनानि भगवता एव सूचितानि वर्तन्ते। तत्र भाष्यकाराः अत्र अस्य श्लोकस्य वर्णनावसरे वदन्ति तत्र ध्यानं नाम शब्दादि विषयेभ्यः श्रोत्रादीनि करणानि मनसि उपसंहृत्य मनः च प्रत्यक्चेतयित्री एकाग्रतया यच्चिन्तनं तद्ध्यानम्। तेन ध्यानेन आत्मनि, अत्र अस्ति ध्यानेन आत्मनि पश्यन्ति। ध्यानेन आत्मनि, आत्मनि नाम बुद्धौ, पश्यन्ति साक्षात् कुर्वन्ति इति अर्थः, साक्षात्कारं कुर्वन्ति इति अर्थः। आत्मानं चेतनम्, आत्मना ध्यान संस्कृतेन अंतकरणेन इति अर्थः। के योगिनः इति प्रथमाधिकारिणः। पुनः दृश्यभिन्नः तद्व्यापार साक्षीभूतः नित्यः आत्मा इति चिन्तनं सांख्ययोगः। आत्मानं पश्य इति मध्यमाधिकारिणः। पुनः कर्मयोगेन चापरे इत्यत्र कर्म एव योगः ईश्वरार्पणबुद्ध्या अनुष्ठीयमानं घटनरूपं योगार्थत्वात् उच्यते गुणतः तेन सत्त्वशुद्धि ज्ञानोत्पत्ति द्वारेण इति अपरे इति उक्तम्। अस्य नैकाः टीकाः वर्तन्ते।
तेषु अहं मधुसूदनी व्याख्याम् उद्धृत्य किञ्चित् अत्र परिष्करोमि। तत्र व्याख्यातारः वदन्ति अत्र अस्य व्याख्याने यः चतुर्विधजनाः केचित् उत्तमाः, केचित् मध्यमाः, केचित् मन्दाः, केचित् मन्दतराः इति। तत्र उत्तमानाम् आत्मज्ञानसाधनम् आह ध्यानेन विजातीय प्रत्ययान्तरितेन सजातीय प्रत्यय प्रवाहेण श्रवण मनन फलभूतेन आत्मचिन्तनेन निध्यासन शब्दोदितेन आत्मनि बुद्धौ पश्यन्ति साक्षात् कुर्वन्ति आत्मानं प्रत्यक्चेतनम् आत्माना ध्यान संस्कृतेन अंतकरणेन केचित् उत्तमाः योगिनः इति अस्य व्याख्यानः वर्तते। ध्यानस्य निर्वचनं सजातीय प्रत्यय प्रवाहतेन श्रवण मनन फलभूतेन आत्मना चिंतनेन निरिध्यासनेन संस्कृत अंतकरणेन बुद्धौ आत्मनि बुद्धौ पश्यन्ति योगिनः इति उत्तमाधिकारिणः इति अधिकारभेदः। पुनः मध्यमानां तावत् आत्मज्ञानसाधनम् उच्यते अन्ये मध्यमाः इति मधुसूदन्यां लिखितमस्ति। योगेन निरिध्यासन पूर्वमादिना श्रवण मनन रूपेण नित्यानित्य विवेकादि पूर्वकेन इमे गुणत्रय परिणामाः अनात्मनः सर्वे मिथ्या भूतान्त साक्षीभूतो नित्यः विभु निर्विकारः सत्यः समस्त जड़ संबंध शून्य अनात्मा हम इत्येवं वेदांत वाक्य विचारजन्य चिंतनेन पश्यन्ति आत्मना आत्मनि इति वर्तते। यथा उक्तं मधुसूदनकार्यैः मधुसूदनवर्यैः। पुनः ये तावत् उत्तमाः वर्तन्ते तेषां विषये उच्यते मन्दानां क्रियमाणेन फलाभिसन्धिरहितेन नाम निष्कामकर्मणा तत्तद्वर्ण आश्रमोचितेन वेदविहितेन कर्म कलापेन च अपरे मन्दाः पश्यन्ति आत्मानम् आत्मनि इति वदन्ति। इति न केवलं टीकायाम् उक्तम् अस्ति अपि तु भगवान् स्वयं तत्र तृतीय अध्याये साक्षात् वदति किं कर्मण्येव तिष्ठन्तु तस्मात् असक्तः सततं कार्यं कर्म समाचर असक्तो हि आचरन् कर्म परम आपनोति पुरुषः। नाम असक्तः कर्म फलाभिसन्धि रहितः असंगः सन् कर्मफलेषु असंगः सन् सः परम आपनोति। तस्मात् ईशावास्येऽपि उक्तमस्ति किं कुर्वन्नेवेह कर्माणि जिजीविषेत् शतं समाः इत्यत्रापि उपनिषत्सु अपि प्रतिपादितम् अस्ति। पुनः तत्रैव उक्तं यज्ञार्थात् कर्मणो अन्यत्र लोकयं कर्मबन्धनः तदर्थं कर्म कौन्तेय मुक्तसंगः समाचर नाम कर्मफलेषु इच्छां विहाय संगम विहाय कर्म कुरु इति निष्काम कर्मणः उपदेशः श्रीमद्भगवद्गीतायां वर्तते इति अभिप्रायः। एतावता त्रिविध विकल्पाः प्रदर्शिताः आत्मज्ञाने। इदानीं प्रश्नः भवति
यः गीतायामेव उक्तं कर्मणे एव संसिद्धिम् आस्था जनकादयः लोकसङ्ग्रहमेवापि सम्पश्यन् कर्तुम् अर्हसि इति गीतायाम् उक्तमस्ति। तत्र जनक अत्र कश्चन विचारः तत्र तत्र टीकासु वर्तते, तत् किञ्चिदत्र प्रस्तौमि। इदानीं जनकः तावत् कृतात्मसाक्षात्कारः आसीत्, तथापि सः कर्म कुर्वन्नेव आसीत्। इदानीं प्रश्नः, क्षणमेकं भो। गीतायां प्रदत्तो वर्तते, ज्ञानिनः कर्मसम्भवः इति सः सिद्धान्तः इदानीं निराक्रियते। न हि प्रत्यक्षे अनुपपन्नमस्ति इति न्यायात्। नाम जनकेन प्रागेव ज्ञानोदयात् यज्ञादीनि कर्माणि अनुष्ठितानि न ऊर्ध्वम् इति वक्तव्यम्। यतः विष्णुपुराणे एव श्रूयते, याजसोऽपि बहून् यज्ञान् ज्ञानव्यवाश्रयः ब्रह्मविद्यामधिष्ठाय कर्तुं मृत्युम् अविद्यया, विष्णुपुराणे श्रूयते इति। यज्ञादि अनुष्ठानात् प्रागेव तस्य ज्ञानसम्पन्नत्वं श्रूयते। तर्हि तावत् जनकस्य यज्ञादि अनुष्ठानसमये तर्हि तस्य समाधानं किम् उच्यते? तावत् जनकस्य यज्ञादि अनुष्ठानसमये मनोमलाः निशेषरूपेण नापगताः, किन्तु ज्ञानेन दग्धप्रायाः आसन् इति अभिप्रायः। यथा निर्वापित अंगारतुल्याः जनकस्य मलः नाम मनोमलाः अवशिष्टाः आसन्। तत्तु विस्फुलिङ्गसदृशाः भवन्ति। यथा तदपि विस्फुलिङ्गाः घातकाः भवन्ति इति कृत्वा तान् अवशिष्टान् मनोमलान् क्षपयितुं चित्तशुद्धिस्थिरतां च सम्पादयितुं सूपपन्ना खलु तस्य जनकस्य यज्ञादि अनुष्ठाने प्रभृति। सुतः प्रश्नः आक्षेपः अयम् आसीत्, जनकस्तावत् कृतात्मा साक्षात्कारः, सः कथं पुनः यज्ञादीनाम् अनुष्ठानं करोति इति कश्चन आक्षेपः आसीत्। इति चेत् जनकस्य ज्ञानेन तावत् सर्वेपि मनोमलाः निशेषरूपेण न दूरीभूताः, किञ्चित् अवशिष्टाः, यथा अंगारतुल्यः, दग्ध अंगारतुल्यः किञ्चित् अवशिष्टाः आसन्। ते अंगारतुल्याः मनोमलाः विस्फुलिङ्गसदृशाः वर्तन्ते। किञ्च विस्फुलिङ्गसदृशाः अपि मलाः अत्यन्तं घातकाः भवन्ति। तान् सर्वान् क्षपयितुं नाशयितुं सः जनकः यज्ञादीनाम् अनुष्ठानं कुर्वन् आसीत् इति। यज्ञादीनाम् अनुष्ठाने तस्य जनकस्य प्रवृत्तिः इति वक्तुं शक्यते। किञ्च एतदपि अवगम्यते, तर्तुं मृत्युम् अविद्या इत्यनेन। तथा मूलरूपा श्रुतिः वर्तते ईशावास्ये, अविद्यया मृत्युं तीर्त्वा विद्यया मृतम् अश्नुते इति। अविद्यया ईश्वर अर्पणबुद्ध्या कृत अग्निहोत्रादि कर्मणा मृत्युं मारकम् अंतकरणमलं
अंतःकरणमलं तीर्त्वा अंतःशुद्ध्या कृतकृत्यो भूत्वा विद्यया आत्मज्ञानेन अमृतं भावप्रधानो निर्देशः। अमृतत्वं मोक्षम् अश्नुते प्राप्नोति इति ये अनन्त आचार्याणाम् अपि व्याख्यानं श्रूयते। तस्मात् नाम इदानीं तत् प्रसङ्गः वर्तते, जनकः मुक्तः आसीत् तर्हि कथं कर्माणि कुर्वन् आसीत् सः इति आक्षेपः। तत्र एकैकः आक्षेपः भवति, तस्य समाधानं च करिष्यते अग्रे। किञ्च स्वयमेव जनकः वदति, अहम् अपि अविद्यया मृत्युं तर्तुकामः करोमि वै, राज्यं याज्ञांश्च विविधान् भोगैः पुण्यक्षयं तथा इति तत्रैव विष्णुपुराणे जनकः साक्षात् वदति। तदा स्पष्टमेव उक्तं तत् कृतकर्मणां पापक्षयादिरूपं फलमपि आख्यान उपास तत्रैव सकल्याण उपभोगैश्च क्षीणयाप अमलस्ततः अवाप सिद्धिम् अत्यन्त पापक्षय फलां द्विजः इति। तस्मात् जनकृत यागादि कर्मणां मनोमल निर्हरणार्थम् इति निषिन्द संशयरहितम् इति। पुनः अन्यः कश्चन आक्षेपः तथा जनकेन ज्ञानपरिपाकोत्तरम् अपि अभिसन्धिपूर्वकं कर्माणि अनुष्ठितानि इति न कथञ्चन वक्तुं शक्यम्। नाम ज्ञानपरिपाक उत्तरम् अपि जनकेन यत् कार्यं यागादिकर्म अनुष्ठितं तत् अभिसन्धिपूर्वकम् अनुष्ठितम् इत्यपि वक्तुं न शक्यते। प्रत्युत कर्मभिः कषायं पाचयित्वा सुप्रवृत्ते ज्ञाने सोऽपि स्वभावतः प्राप्तं संन्यासेन आशिष्येत् इति प्रतिपत्तुं युक्तं भवति। तथा च कञ्चित् जनकमेव प्रकृत्य उक्तं महाभारते, विदेहराज्यं च तथा प्रतिष्ठाप्य सुतस्य वै यतिधर्मम् उपासंश्च अपि अवसन् मिथिलाधिपतिः सांख्योक्त ज्ञानमधीयानः योगशास्त्रं च कृष्णशः धर्माधर्म च राजेन्द्र प्राकृतं परिगर्हयन्। तदेव जनकादयः राजर्षयः ज्ञानिनाम् अग्रेसराः कर्मयोगेनैव संसिद्धिम् आस्थिताः इत्यादि रामानुज प्रतिपादने अपि अप्रतिष्ठित मूलतया प्रविघातम् आपाद्यमाने ज्ञानोत्तरम् अपि कर्म आवश्यकम् एव इति जल्पतां नव्यानाम् अल्पमपि कलाशिल्पं सुदूरम् एव पास्तं नात्र मृतमारणं क्रियते। इदानीं अन्यः कश्चन आक्षेपः, ननु जनकस्य सन्यासः नोपपद्यते। कथं ब्राह्मणस्य आश्रमा चत्वारः, क्षत्रियस्याद्यः त्रयः, वैश्यस्याद्यौ इति। पुनः चत्वारः ब्राह्मणस्य उक्ता आश्रमा श्रुतिचोदिताः, क्षत्रियस्य त्रय प्रोक्ता, द्वावैको वैश्यशूद्रयोः इत्यपि धर्मशास्त्रेषु श्रूयते। तर्हि क्षत्रियस्य जनकस्य सन्यासाधिकारः सन्यासे कथम् अधिकारः इति कश्चन आक्षेपः। तत्र एवं प्राप्ते उच्यते, त्रयाणां वर्णानां वेदम् अधीत्य चत्वार आश्रमाः ब्राह्मणक्षत्रियो वापि वैश्यो वा प्रव्रजेत् गृहात् इति मल्लिनाथ उदाहृत धर्मसूत्र स्मृति प्रमाणादिभिः एतत् सिद्धं भवति। त्रैवर्णिकानामपि प्रवर्ज्याधिकार बोधनात् अनेन सूत्रे।
एवं तत्र तत्र श्रूयते संन्यासम् उक्तं वर्तते। अथ धर्मयोगे तस्मिन् योगधर्मम् अनुष्ठिता महीमं महीमनुर्वचारैका सुलभा नाम भिक्षुकी इति महाभारते पुनः स्त्रियापि सुलभायाश्च यतिधर्मव्यपाश्रयणं नाम स्त्रियापि यतिधर्म स्वीकर्तुं शक्यते इति महाभारते श्रूयते। तत्र वार्तिककारचरणैरपि सर्वाधिकार विच्छेदि इत्यादिना विद्वत् संन्यासे अधिकार नियमाभावाच्च तत् साधितत्वाच्च न जनकस्य संन्यास असंभवः इति शङ्कनीयः इति वार्तिकाराः अपि वदन्ति। अर्थात् विद्वत् संन्यासे अधिकार नियमः नास्ति इति वार्तिकाराणाम् अभिप्रायः। पुनः पूर्व उदाहृतानि वचनानि इतो ब्राह्मणानाम् अयं धर्मः यद्विष्णोः लिङ्गधारणं राजन्य अवश्ययो इति दत्तात्रेय मुनेर्वचः इति एवं बहूनां स्मृतीनाम् उदाहरणेन तन्मतं खण्डयामः वयं। पुनः क्षत्रियस्य जनकादेः कथं कर्मणा ज्ञाननिष्ठा प्राप्ति इत्यपि कश्चन पक्षः अत्र वर्तते, आक्षेपः वर्तते। ब्राह्मणा विविदिशन्ति इति श्रुत्या ब्राह्मणस्यैव ज्ञानार्थकं विधानात् ब्राह्मणकृत निष्कामकर्मणामेव चेतशुद्धिद्वारा ज्ञानसाधनत्व अवगमात् न च कर्मणा एव इत्यादि प्रकृतस्मृतेः श्रुतिकल्पनया जनकादिकर्मणां तथात्वबोधकत्वं स्यात् इति वाच्यम्। अतः प्रत्यक्षश्रुत्या ब्राह्मणाधिकार परया स्मृतेः दुर्बलयाः बाधेन श्रुतिकल्पकत्व अनवकाशः। वस्तुतः किमस्ति नाम अत्र ब्राह्मणा विविदिशन्ति इति उपनिषत्सु वर्तते इति श्रुत्या ब्राह्मणस्यैव ज्ञानार्थकर्म विधानं श्रूयते। तर्हि नाम ब्राह्मणस्यैव निष्कामकर्मणा चेतशुद्धिद्वारा ज्ञानसाधनत्वम् अवगम्यते इति चेत् श्रोतव्यो मंतव्यो निदिध्यासितव्य आत्मावारे श्रोतव्य द्रष्टव्य श्रोतव्य मंतव्य निदिध्यासितव्यः इति अत्र वर्णविशेषस्य निर्धारणं नास्ति। मुमुक्षोः श्रवणादिसाधनं तु निर्विशेषरूपेण वर्तते इति कृत्वा जनकस्यापि तथा भवितुम् अर्हति इति कृत्वा कर्मणा एव सिद्धि लभ्यते। एवं रूपेण भगवद्गीतायाम् अस्माभिः एवं समन्वयः कर्तव्यः इति मे अभिप्रायः। वस्तुतः अस्माकं सिद्धान्तस्तु ज्ञानयोगे एव, परन्तु यदि अस्माभिः समन्वयः प्रदर्शनीयः तर्हि क्रममुक्ति प्रदाने कर्म कारणं भवति। अर्थात् कर्मणा अंतःकरणशुद्धि शुद्धे अंतःकरणे च चैतन्यस्य प्रतिबिम्बं प्रतिफलति, तेन ज्ञानं जायते, तेन च मोक्षः भवति इति एवमेव प्रतिपाद्य मदीयां वाणीं विरमामि। धन्यवादः। हरि ओम्। महोदय, केषाञ्चन प्रश्नः अस्ति चेत् प्रष्टुमर्हन्ति।
महोदय हाँ हाँ पृच्छन्तु। छात्राणां हाँ प्रश्नाः हाँ हाँ सन्ति पृच्छामि। हाँ पृच्छन्तु छात्रेषु कश्चन पृच्छन्तु। प्रष्टुमिच्छन्ति चेत् प्रष्टुमर्हन्ति। भवत्सु कोऽपि प्रष्टुमिच्छति चेत् पृच्छन्तु। अस्तु तर्हि समापयामि महोदय। एवम् एवम्। आं महोदय। अद्यतनं चतुर्थं चरणं महोदयैः राधाकान्तपण्डमहाभागैः अत्यन्तं सुमनोज्ञया शैल्या व्याख्यातम्। अपि च अत्यल्पे काले सम्पूर्णामपि भगवद्गीताम् उन्मथ्य तस्य सारांशः अस्माकं कृते प्रतिपादितः। रघुवंशीयं पद्यम् एवं विद्यते यत् तस्य धर्मरतिरासीत् वृद्धत्वं जरसा विना। एतद् अस्माभिः स्पष्टम् अवलोकितं। महोदयैः एवं सम्पूर्णापि भगवद्गीता तत्र च कर्मणः भक्तेः ज्ञानस्य च प्रत्येकं वैशिष्ट्यं महोदयैः सुष्ठु व्याख्यातं। कर्मणः ये कर्मिणः तेषामपि आत्मज्ञाने अधिकारः कथं भवितुमर्हति। यतोहि ये कर्मिणः ते शास्त्रोक्तं कर्म कृत्वा कुर्वन्नेवेह कर्माणि इत्यादि श्लोकः उदाहृतः, मन्त्रः उदाहृतः, कुर्वन्नेवेह कर्माणि इत्यादिकं। तत्र तेषां क्रममुक्तौ अधिकारः, अर्थात् कर्म कृत्वा चित्तशुद्धिमवाप्य ते क्रमशः मुक्तिं प्राप्तुमर्हन्ति इति। ये तावत् भक्ताः भागवताः सन्ति तेऽपि उपासनया क्रमशः मुक्तिम् अवाप्तुमर्हन्ति। परन्तु श्रीमद्भगवद्गीतायाः तात्पर्यं कुत्र? यद्यपि श्रीमद्भगवद्गीतायां सर्वेषामपि नाम दार्शनिकानां समन्वयः भवितुम् अर्हति, परन्तु भगवतः तात्पर्यं कुत्र वर्तते इति महोदयैः स्पष्टम् अस्माकं कृते उक्तं वर्तते। मद्भक्त एतद् विज्ञाय मद्भावायोपपद्यते, अर्थात् ज्ञानेनैव मोक्षः इति। यथा उपनिषत्सु महावाक्यानि अम्नातानि सन्ति, तत्त्वमसि अयमात्मा ब्रह्मम्। श्रीमद्भगवद्गीतायाः अपि महावाक्यानि उद्धृत्य महोदयैः अस्माकं कृते बोधितं यत् श्रीमद्भगवद्गीतापि एकं मोक्षशास्त्रम् इति। तथा हि क्षेत्रज्ञं चापि मां विद्धि, अपि च ज्ञानी त्वात्मैव मे मतम् अविभक्तं विभक्तेषु इत्यादि श्लोकाः महोदयैः उद्धृतः। श्रीमद्भगवद्गीतायां केचन आत्मभेदं विलोक्य वक्तुमर्हन्ति यत् भगवतः तात्पर्यम् आत्मभेदे, तदपि महोदयैः निरस्तम्। उद्देश्ये विशेषणम् अविवक्षितम् इत्यादि गृहैकत्वन्यायेन तत्सर्वं निराकृतं वर्तते। एवं वेदान्तविज्ञानसुनिश्चितार्थाः इति ज्ञानिनां तदेव ब्रह्मत्वं विद्धि इति नाम उपासकानाम् एवं कुर्वन्नेवेह कर्माणि इत्यादि मन्त्राणां श्रीमद्भगवद्गीतायामपि स्पष्टं समन्वयः महोदयैः प्रदर्शितः वर्तते। एवं महोदयानां भाषणेभ्यः वयम् अत्यन्तम् उपकृताः। महोदयम् अनुरुन्धे इतः परमपि अस्माभिः सह भवन्तः आगच्छन्तु, अस्माकं कृते एतादृशं व्याख्यानं कुर्वन्तु, वयम् अत्यन्तम् उपकृताः भविष्यामः। धन्यवादाः महोदय। धन्यवादः। अधुना सर्वेभ्यो नमः। निवेदयितुम् अहं संयोजकमहोदयम् अनुरुन्धे। ओं पार्थाय प्रतिबोधितं भगवता नारायणेन स्वयं व्यासेन ग्रथिता पुराणमुनिना मध्ये महाभारतम्। ओं सीतारामाय नमो नमः। इदानीं यावत् डॉक्टर राधाकान्त पंडा महाभागानां
गुरुगम्भीरं भाषणं वयं सर्वे श्रुतवन्तः। इमे महाभागा न केवलं वेदान्तशास्त्रे व्युत्पन्नाः अपि तु व्याकरण मीमांसा न्यायादि शास्त्रेष्वपि प्रगाढ पाण्डित्यं प्रकटितम् इति तेषां भाषणेन प्रतिपादितम्। वयं सर्वे येषां महाभागानां भाषणं श्रुत्वा आनन्दिता कृतकृत्याः जाताः। तस्मात् कारणात् महाविद्यालयपक्षतः केन्द्रीय संस्कृत विश्वविद्यालय पक्षतः धन्यवादं निवेद्य अत्र सत्रस्य समापनं मया क्रियते। तदनन्तरं अधुना शान्तिपाठः भविष्यति। सर्वे आगच्छन्तु शान्तिपाठः। ॐ सर्वे भवन्तु सुखिनः भवन्तु सुखिनः सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु ओम शांति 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 शान्तिः। महोदय तर्हि समापयामि। एवं धन्यवादाः सर्वेभ्यो धन्यवादाः। नमस्कारान् च वितनोमि। महोदय नमस्कारः।